प्रारब्धमस्ति वा? द्वितीय षष्ठ सप्त सर्वे सन्ति वा? कृष्ण गोपाल परीक्षायां चतुर्थपरिच्छेदः पूर्णतया भवति। पञ्चमपरिच्छेदे एकाङ्कप्रश्नाः सम्भवेयुः, दीर्घप्रश्नः न भवति। चतुर्थपरिच्छेदः पूर्णतया भवति। यावत्पर्यन्तं पाठितं नाम तत्र एतदस्ति खलु यत्परशब्दः असशब्दार्थः तावत्पर्यन्तम् एकाङ्कप्रश्नः सम्भवेत् तावदेव। चतुर्थपरिच्छेदे एव पूर्णतया भवति। अस्माकमासीत् तत्र व्यक्तिविवेककारस्य मतं। व्यक्तिविवेककारः ध्वनिसिद्धान्तम् अनङ्गीकुर्वन् अनुमानप्रमाणे व्यञ्जनामन्तर्भावयितुं प्रवृत्तः अस्ति। तत् इदानीं प्रकरणं चलति। यच्च ब्रह्मधार्मिक इत्यादौ प्रतीयमानं वस्तु जलकेलिक तरल करतल मुक्त पुनःपिहित राधिकावदनः जगदवतु कोकयूनोः विघटन संघटन कौतुकी कृष्ण इत्यादौ च रूपकालंकारादयः अनुमेया एव। ब्रह्मधार्मिक विस्रब्धा इति श्लोकः भवद्भिः पूर्वं दृष्टः अस्ति। ब्रह्मधार्मिक विस्रब्धः सः शुनकः मारितः अद्य तेन गोदा नदी कच्छकुञ्जवासिना दृप्तसिंहेन इति श्लोकः। गाथा सप्तशत्याः अयं श्लोकः। तत्र भ्रम इति वाच्यस्तरे दृश्यते। भ्रमधार्मिक विस्रब्धः। मा भ्रम इति व्यङ्ग्यार्थः इति निर्णीतः। मा भ्रम इत्येव व्यङ्ग्यार्थः लभ्यते। सत्यम्। व्यक्तिविवेककारः उक्तवान् अयं व्यङ्ग्यः अर्थः इति यः उच्यते सः व्यञ्जनया न लभ्यते, अनुमानेन लभ्यते। यतोहि साहित्यशास्त्रे उच्यते अत्र व्यङ्ग्यार्थः अस्ति कस्याश्चित् सङ्केतस्थानमस्ति। सङ्केतस्थानं प्रति गच्छति धार्मिकः प्रत्यहं गच्छति। सङ्केतस्थानं प्रति सः प्रत्यहं गच्छति चेत् अस्याः क्लेशः भवति इति कारणात् सा किं चिन्तितवती कथञ्चित् धार्मिकः वारणीयः इतः सः नागच्छेत् अत्र इति चिन्तितवती। मागच्छतु इति वक्तुं न शक्यते। किमर्थम् इत्यादिकं सः वृद्धः पृच्छति।
तस्मात् किमपि उक्त्वा तस्य परिहारः कर्तव्यः अस्ति। बालकादीन् प्रति अस्माभिरपि उच्यते व्याघ्रः अस्ति तत्र इत्यादिकं न गन्तव्यमिति सः जानाति। एवमेव एतत् एषः धार्मिकः शुनकाद् बिभेति इति एषः वस्तुतः जानाति। तस्मात् तव अत्र मार्गरोधकः यः शुनकः अस्ति सः तेन दृप्तसिंहेन मारितः। स च दृप्तसिंहः गोदातीरे एव तिष्ठति यत् स्थानं तव सम्प्रति गन्तव्यमस्ति। शुनकस्तु मारितः, बाधः नास्ति इदानीं, तस्मात् भ्रम इति वाच्यस्तरे अर्थः लभ्यते। शुनकात् बिभेति अयं मार्गे। भय उत्पादकः शुनकः इदानीं नास्ति इति कारणात् विघ्नाभावात् अतिसर्गः। गच्छतु गच्छतु, अतिसर्गः लोट्, गच्छतु। भ्रम विधिः वाच्यार्थे भवति, किन्तु तस्याः प्रतिपाद्यः अर्थः कः अस्ति? धार्मिक अरे अत्र मा गच्छतु प्लीस्, क्लेशः सम्भवति मम। धार्मिकः तद्वाक्यं श्रुत्वा किं चिन्तयति? मम बाधकः शुनकः, इतः परं नास्ति मया भ्रमणं कर्तुं शक्यं। स च मारिता अस्ति। केन मारिता अस्ति? ओ दृप्तसिंहेन गोदातीरनिवासिना, सामान्यापि न सः पान्थः, प्रवासी नास्ति, निवासी। सोऽपि सम्प्रति दृप्तः, तेन मारितः। तर्हि तत्स्थलं भयङ्करमस्ति, तत्र तु न गन्तव्यम्। शुनकाभावात् भ्रमणं मम इदानीं सिद्धं, किन्तु सिंहः वर्तते इति कारणात् तत्प्रदेशः भ्रमणयोग्यः न भवति। भ्रमणं न कर्तव्यम्। प्रतिषेधात्मकः अर्थः विद्यते। सः अर्थः व्यङ्ग्यार्थः इति साहित्यशास्त्रे उक्तम्। अभिधया न प्रतिपाद्यते संकेताभावात्, लक्षणया न प्रतिपाद्यते तस्यापि कारणाभावात्। मुख्यार्थ बाधादि संभवः अस्ति चेदेव सा प्रवर्तते, तथा तु नास्ति अत्र। तस्मात् उपलभ्यमानः अर्थः कया वृत्त्या इति प्रश्ने सति काचित् अन्यावृत्तिरङ्गीकरणीया व्यञ्जनानाम्ना अस्माभिरुच्यते इति आलङ्कारिका। महिमभट्टः अत्रैव विप्रतिपद्यते। अनुमेयः अयमर्थः कथमनुमानम्? गोदातीरं श्वभीरुभ्रमणायोग्यम् सिंहसत्वात्, दृप्तसिंहसत्वात् एवं वक्तुं शक्यते। गोदातीरं श्वभीरुभ्रमणायोग्यं। श्वभीरुः अयं शुनकादपि बिभेति, सिंहात् कुतः न बिभेति? गोदातीरं श्वभीरुभ्रमण अयोग्यं। किमर्थं? सिंहसत्वात्। दृप्तशब्दप्रयोगः अस्ति, दृप्त इति संयोज्य वक्तुं शक्नुमः। दृप्तसिंह, दृप्तसिंहसत्वात्। दृष्टान्तः वक्तव्यश्चेत् किं वक्तव्यं? शशादिवत्। दृष्टान्तः उच्यते खलु अनुमाने। पर्वतः वह्निमान् धूमात् यथा महानसः, तथैव गोदातीरं भीरुभ्रमण
अयोग्यं दृप्तसिंहसत्वात् शशादिवत्। शशः यः अस्ति शुनकाद् बिभेति अवश्यम्, सिंहादपि बिभेति, सपक्षः। उदाहरणं दत्तं, अनुमेय एव अर्थः अयं, सम्यक् अनुमानं प्रदर्शितम्, बहु सम्यक् प्रदर्शितम्। आलङ्कारिकाणाम् अहं चिन्तये प्रायः क्लेशः अस्ति, आलङ्कारिकाः प्रायः अत्र स्खलन्ति। अन्यः अपि श्लोकः महिमभट्टेन उद्धृतः अस्ति। अन्यः कश्चन श्लोकः जलकेलि तरल करतल मुक्त पुनः पिहित राधिकावदनः जगदवतु कोकयूनोः विघटन संघटन कौतुकी कृष्ण। कृष्णः जगदवतु, कृष्णः लोकं रक्षतु इत्यस्ति। कृष्णः कीदृशः इति वर्णयति कविः। जलकेलि तरल करतल मुक्त पिहित राधिका वदनः। जलकेलि काले जलकेल्यां सः किं कृतवान्? राधिकायाः मुखम् एकवारम् आच्छादयति, पुनः तत् हस्तं निष्कासयति, एवं करोति। क्रीडार्थं पृष्ठतः समागत्य किं करोति? एवं मुखं गृह्णाति, एकवारम् आच्छादयति, आच्छादयति, निष्कासयति। तथैव वर्णितं जलकेलि तरल करतल। तरल नाम चञ्चल, अत्र तरल शब्दस्य एक्टिव् इत्यर्थः। एक्टिव्, तरल, तरलहस्त, बहु एक्टिव्। तरलेन करतलेन मुक्तं पुनः पिहितं, मुक्तं पुनः पिहितं राधिकायाः वदनं यस्याः सा, न येन सह, येन सह। जलकेलि काले तरलेन करतलेन मुक्तं पुनः पिहितं राधिकायाः वदनं येन सह। जलकेलि तरल करतल मुक्त पुनः पिहित राधिका वदनः श्रीकृष्ण। जलकेलि काले पृष्ठतः समागत्य तस्याः मुखं गृहीतवान्, एवं गृह्णाति, पुनः एवं गृह्णाति, एवं। आत्मीयापि तथा कुर्वन्ति खलु, पृष्ठतः तूष्णीमागत्य झटिति एवं गृह्णाति, कः इति न ज्ञायते। हे मुञ्चतु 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 इति आग्रहं कुर्मः, तथापि न त्यजति। एषापि प्रायः इत्थं कर्तुम् उद्युक्तः, तत्र किमपि अन्यत् तेन दृष्टं तद् वर्णयति सः। कोकयूनोः, कोकदम्पत्योः, कोकपक्षी नाम चक्रवाकपक्षी। चक्रवाकपक्षी चन्द्रप्रकाशः अस्ति चेत् एकत्र तिष्ठति। चक्रवाकपक्षिणौ दम्पती एव स्तः सर्वदा, तत् जोडी भवतः चक्रवाकपक्षी। कोकयूनोः, कोकदम्पत्योः किं कृतवान्, किं जातं? तयोः संघटनं विघटनं। संघटनं नाम एकत्र संयोगः, संघटनं विघटनं नाम विभजनं, वियोगः। कृष्णः राधिकायाः मुखं यदा आच्छादयति तदा विघटनं, राधिकायाः मुखं यदा सः मुञ्चति तदा किं भवति?
सङ्घटनं भवति। तत्र तद्दृष्ट्वा कृष्णः कौतुकं प्राप्तवान्, कुतूहलं प्राप्तवान्। कौतुकं यस्य अस्ति सः कौतुकी, कौतुकी कृष्णः। कोकयूनोः वियोगं संयोगं च दृष्ट्वा कौतुकी कृष्णः यः अस्ति सः जगत् अवतु, लोकं रक्षतु इति भवति। जलकेलि समये हस्तेन राधिकायाः मुखम् एकवारम् आच्छादयति, पुनः तत् विच्छादयति, आच्छादयति विच्छादयति। तेन किं जातं? कोकदम्पत्योः पुरस्तात् वर्तमानयोः कोकदम्पत्योः किं जातं? संयोगः वियोगः, संयोगः वियोगः इति। यदा अत्र स्विच् अस्ति, आन् क्रियते चेत् एतत् भ्रमति, आफ् क्रियते चेत् न भ्रमति एव। अथवा दण्डदीपः, अत्र स्विच् आन् क्रियते चेत् ज्वलति, आफ् क्रियते चेत् न ज्वलति। एवं कृष्णः अत्र एवं करोति, तत्र किमपि आक्षन् भवति। किमर्थं स्यात् भवतां दृष्ट्या? जादू अस्ति वा किमपि? भवतां हृदये किं स्फुरति? कोकयूनोः भवद्भिः किमुच्यते? सहृदया एव भवन्तः। तथा करोति। दर्पणकारः उक्तवान् अत्र रूपकालङ्कारः व्यङ्ग्यः। यतोहि एवमुच्यते चेत् किं भवति? राधिकायाः मुखं चन्द्रः इति ध्वनिः। अवश्यम्। अलङ्कारशास्त्रोपकण्ठे कश्चन श्लोकः भवद्भिः दृष्टः आसीत्। गोदावरीतीरे सीता यदा तीरे तिष्ठति तदा सरिति स्थितानि पद्मानि फुल्लन्ति। रामः सीतां प्रति साक्षात् उक्तवान्, त्वं यदा तत्र तीरे तिष्ठसि तदा तत्रत्यानि पद्मानि फुल्लन्ति। भवती तत्र यदा न तिष्ठति तदा निद्रान्ति। न तथा न। भवती यदा तत्र तिष्ठति तदा निद्रान्ति पद्मानि, भवती यदा न तिष्ठति तदा फुल्लन्ति। तर्हि पद्मं चन्द्रप्रकाशे एव संकुचति। चन्द्रः नास्ति चेत् विकसति। चेत् किं जातं? तव मुखं चन्द्रः, तव मुखं चन्द्रः इति वक्तव्ये रामः एवं वर्णितः। तव मुखं चन्द्रः, अत एव तत्र तथा एक्शन् दृश्यते। अन्यथा चन्द्रवत् अस्ति चेत् तथा न एक्शन्। अत्रापि तथैव चन्द्रप्रकाशे तति कोकदम्पत्योः संयोगः दृश्यते लोके। चन्द्रः नास्ति चेत् वियोगः दृष्टः लोके। राधिकायाः हास्यं कृष्णः यदा आच्छादितवान् तदा वियोगः कोकयूनोः यदा विच्छादयति कृष्णः तदा पुनः चन्द्रस्य दर्शनात् पुनः संयोगः। रूपकालङ्कारो व्यङ्ग्यः राधिकायाः मुखं चन्द्रः। कविः तथा वर्णयितुम् इच्छति। तादृशः कृष्णः, कौतुकी कृष्णः कथं वर्णयति कवि? कौतुकी कृष्णः
कोकयूनोः एवम् एकवारं संयोगः भवति, परस्मिन् क्षणे वियोगः भवति, एवं सः किमुच्यते, रिमोट् कंट्रोल द्वारा अस्माभिः एतत् क्रियते खलु, तद्वत् तत्र दृश्यते। रिमोट् कंट्रोल कार्यमेतत्। जलकेलि तरल करतल मुक्त पुनः पिहित राधिका वदनः जगदवतु कोकयूनोः विघटन संघटन कौतुकी। कोकदंपत्योः संयोगे विप्रयोगे च कृष्णः कौतुकी। संयोगं विप्रयोगं च कथमुत्पादयति? राधिकायाः हास्यम् आच्छादयन् विच्छादयंश्च उत्पादयति। तत् कृष्णस्य काचित् क्रीडा। कृष्णस्य रूपमपि तादृशमेव, लीलामयं तत्। तदानुगुण्येनैव कविः वर्णितवान् इति बहु रमणीयमिदं गद्यं, बहु रमणीयम्। इत्यादौ रूपकालङ्कारः अनुमेयः इति महिमभट्टः, व्यङ्ग्यः इति अलङ्कारिकः। अनुमेय एव। तथा हि अनुमानं नाम पक्षसत्व सपक्षसत्व विपक्षौ व्यावृत्तत्व विशिष्ट लिंगात् लिंगिनः ज्ञानम्। लिंगम नाम हेतुः, लिंगी नाम साध्यं। लिंगी साध्यं भवति, लिंगम हेतुः भवति। अनुमाने हेतुना साध्यांशः अनुमीयते। हेतुना एव खलु धूमरूप हेतुः अस्ति इति कारणात् अस्माभिः वह्निरनुमीयते पर्वते। अर्थात धूमः लिंगम हेतु, लिंगी वह्निः हेतुमान्। तस्मात् लिंगात् लिंगिनो ज्ञानम् अनुमानं भवति। लिंगम कीदृशं स्यादिति पूर्वम् उक्तवान् सः। पक्षसत्व विपक्षौ सपक्षसत्व विपक्षौ व्यावृत्तत्व विशिष्ट लिंगम भवेत्। अर्थात पक्षे तिष्ठेत्, पर्वते भवेत् प्रथमं, सपक्षेऽपि भवेत्। महानसेऽपि तथा स्यात् खलु सपक्षः। विपक्षौ व्यावृत्तः अपि भवेत् हेतुः, तथैव स्यात् खलु। विपक्षाः ये वर्तन्ते ततः व्यावृत्तः स्यात् हेतुः, तत्र न भवेत्। भवति चेत् किं भवति? व्यभिचारः भवति। हेतोः व्यभिचारः सम्भवति। पक्षे सपक्षे च तस्य सत्वम् आवश्यकं, भावः आवश्यकः। सत्वं नाम भावः, अस्तित्वं, वर्तमानत्वं। विपक्षात् सः व्यावृत्तः स्यात्, ततः निवृत्तः स्यात् सः, अर्थात् तत्र सः न वर्तेत, न भवेत् हेतुः। तादृश हेतुतः साध्यस्य ज्ञानम् अनुमानं भवति। सत्यम्। हेतुः शुद्धः वर्णितः अत्र। पक्षे भवेत्, सपक्षे भवेत्, विपक्षे न भवेत्। तादृशेन लिंगेन अर्थात हेतुना लिंगिनः अर्थात साध्यस्य वह्नेः ज्ञानम् अनुमानं भवति। पर्वतो वह्निमान् धूमात् इति तथैव जातम्। पक्षसत्व सपक्षसत्व विपक्षौ व्यावृत्तत्व विशिष्ट लिंगात् लिंगिनः ज्ञानम्। एतद् भवद्भिः ज्ञायते एव, तर्कसङ्ग्रहे अस्ति, एवमेव अस्ति। तत्र भावः इत्थमेव अस्ति। वाक्यं भिन्नमस्ति, भावः समानः एव अस्ति।
ततः तत्कारणात् किं भवति ततश्च वाच्यात् असम्बद्धः अर्थः तावत् न प्रतीयते। महिमभट्टः एव इदानीं मैक् स्वीकृतवान् अस्ति भाषणार्थं, तस्य एव प्रवृत्तिः अग्रे अग्रे अस्ति। एव भवतु इति। महिमभट्टः कः इति कश्चन पृष्टः, अन्यः उक्तः थू मा पृच्छतु पुनः। सः काञ्चित् कथाम् उक्तवान्। कञ्चन युवकः समागत्य महिमभट्टस्य गृहं कुत्र इति पृष्टवान्। पुनः मा पृच्छतु, यत्र भवान् एवमेव गच्छतु, अग्रे अग्रे गच्छतु, स्ट्रेट् गच्छतु, गृहाणि दृश्यन्ते, तत्र कस्यचित् गृहस्य पुरस्तात् आम्रवृक्षाः सन्ति, आम्रवृक्षे स्थिताः पक्षिणः जैमिनिसूत्राणि कण्ठस्थीकुर्वन्ति तद्गृहं। पुनः मा पृच्छतु क्वापि मार्गे। आम्रवृक्षस्थाः पक्षिणः जैमिनिसूत्राणि कण्ठस्थीकुर्वन्ति। अथातो धर्मजिज्ञासा सामान्यं नास्ति। महिमभट्टः तादृशः। मीमांसाशास्त्रस्य अध्यापकः, कुलपति कश्मीरदेशे, तादृशः कथयन्नस्ति। मैक् स्वीकृतवान् सामान्यः न, दर्पणकारस्य कदाचित् पराजयः अपि सम्भवेत्। वाच्यात् असम्बद्धः अर्थस्तु न प्रतीयते, तत् सत्यमेव अस्ति। वाच्यसम्बन्धं विनाय यः कोऽपि अर्थः न प्रतीयते। वाच्यार्थः किं करोति? प्रकरणादिकं पुरस्कृत्य एव अर्थं प्रतिपादयति, तद्वारा एव अर्थप्रतीतिः। विना सम्बन्धं यः कश्चन अर्थः न प्रतीयते। गृहं गच्छ इत्यस्य अर्थः स्नानं कुरु इति न अर्थः इत्याद्याः अर्थाः न सम्भवन्ति। यः कश्चन अर्थः न प्रतीयते। प्रकरणादिसम्बद्धार्थ एव प्रतीयते, प्रकरणादिकञ्च वाच्याधीनं भवति। तस्मात् वाच्यसम्बद्ध एव अर्थः व्यङ्ग्यार्थे अपि तथैव भवति। वाच्यसम्बद्ध एव अर्थः व्यङ्ग्यस्तरे। अनुमानेऽपि तथैव। हेतुसाध्ययोर्मध्ये नियतसाहचर्यम् अस्ति चेदेव तादृशम् अनुमानं सम्भवति। यत्र यत्र धूमः तत्र तत्र वह्निः इति व्याप्तिः अस्ति चेदेव भवति। साहचर्यज्ञानम् आवश्यकं हेतुसाध्ययोर्मध्ये, नियतसाहचर्यज्ञानम् आवश्यकं, सामान्यमपि न, नियतसाहचर्यज्ञानम् आवश्यकं। यत्र यत्र धूमः तत्र तत्र वह्निः। अन्यथा अतिप्रसङ्गः स्यात्। महिमभट्टः उक्तवान्, अन्यथा अतिप्रसङ्गः। यः कोऽपि अर्थः प्रतीयते चेत् पर्वते सिंहः अस्ति धूमात् न सम्भवति। अर्थात् हेतुसाध्ययोर्मध्ये कश्चन नियतः सम्बन्धः अस्ति। तेन सम्बन्धेन एव तत्र द्रष्टा वह्निः तत्र अस्ति इति अनुमानं करोति। अत्रापि तथैव वाच्यार्थः अपरः अर्थः इति यौ द्वौ अर्थौ स्तः, एतयोर्मध्ये कश्चन सम्बन्धः वर्तते एव। असम्बद्धः अर्थः न प्रतीयते। यदि प्रतीयते तर्हि अन्यथा प्रसङ्गः स्यात्। यः कोऽपि अर्थः प्रतीतः स्यात्, येन केनचित् अर्थेन यः कोऽपि अर्थः लभ्येत इति भवति। इति बोध्यबोधकयोः अर्थयोः कश्चित् सम्बन्धः अस्त्येव। तत्र वाक्यस्य विरामः प्रदर्शितः, विरामः न भवेत्। हिन्दीजनानाम् अयं प्रमादः। हिन्दीजनानाम् इति शब्दार्थज्ञानं नास्ति, अवश्यं नास्त्येव। प्राचीनानाम् आसीत्। इति शब्दः न ज्ञायते। यत्र कुत्रापि इति प्रेम, इति शब्दप्रयोगः एव नास्ति। एवम् इति अर्थः तैः स्वीकृतः। इति शब्दः एवम् इति अर्थः
न तथा एव अर्थः इति शब्दस्य। तत्र अस्ति वा तथा? विरामः प्रदर्शितः खलु। अन्यथा अतिप्रसङ्गः स्याद् इति बोध्यबोधकयोरर्थयोः कश्चित् सम्बन्धः अस्ति एव। एवं बोध्यस्य बोधकस्य च मध्ये कश्चन सम्बन्धः अवश्यम् अस्ति एव इति अङ्गीकरणीयं भवति। गतोस्तमर्कः इत्यत्र यः सूर्यः अस्तं प्राप्तवान् इति वाच्यार्थः अस्ति, सः बोधकः। संध्यावन्दनं कुरु इति अर्थः बोध्यः, लभ्यमानः अर्थः, परं लभ्यमानः अर्थः, परं बोध्यमानः अर्थः। अर्थात् वाच्यार्थः तमर्थं स्फोरयति, अर्थात् व्यञ्जयति, प्रकाशयति। वाच्यार्थः तत्र बोधकः, व्यङ्ग्यार्थः बोध्यः। अनुमाने तु बोधकः हेतुः धूमः, बोध्यः साध्यभूतः वह्निः। बोधकयोर्मध्ये कश्चन सम्बन्धः आवश्यकः। तथा सम्बन्धस्तु वर्तते एव। अन्यथा प्रसङ्गः स्यादिति बोधकयोः अर्थयोः कश्चित् सम्बन्धः अस्त्येव। ततश्च बोधकः अर्थः लिङ्गं, बोधकः अर्थः लिङ्गं, वाच्यार्थः कारणं, हेतुः। धूमस्थानीयः अत्र वाच्यार्थः, वह्निस्थानीयः व्यङ्ग्यार्थः। बोधकः अर्थः लिङ्गं, बोध्यश्च लिङ्गी, लिङ्गी नाम साध्यं, लिङ्गी नाम हेतुमान्, हेतुमान् अर्थः साध्यत्वेन उच्यते लिङ्गी इत्यत्र। बोधकस्य अर्थस्य पक्षसत्वं निबद्धमेव। बोधकः अर्थः यः अस्ति वाच्यार्थः, तस्य पक्षसत्वम् अस्ति। अर्थात् अत्र पक्षः कः कल्पनीयः भवतां दृष्ट्या? पर्वतो वह्निमान् धूमादित्यत्र पर्वतः पक्षः जातः। पर्वते वह्निः अनुमीयते, पर्वतः पक्षः, वह्निः साध्यः, धूमः हेतुः। जलकेलि तरल करतल मुक्त पुनःपिहित राधिकावदन जगदवतु कोकयूनो विघटन संघटन कौतुकी कृष्ण। पक्षसत्वं निबद्धमेव अस्ति। वाच्यस्तरे तद् वर्ण्यते। पक्षसत्वं निबद्धमेव अस्ति। अर्थात् हेतुः पक्षे अस्ति इति उक्तं, वाच्ये उक्तं। कोकपक्षिणोः संघटनं विघटनं वाच्यस्तरे अस्ति खलु। कोकयूनोः, कोकयुवकयोः, युवतिश्च युवा च युनौ इत्युच्यते। युनो कोकयूनोः वाच्यस्तरे उक्तं, पक्षे अस्ति। अर्थात् कोकपक्षिणोः संघटनं विघटनं हेतुः। साध्यांशः कः? राधिकायाः मुखं चन्द्रः इति साध्यांशः। भवद्भिः पर्वतः वह्निमान् धूमादित्यत्र स्वीक्रियते, तथैव 100% अन्वयः अत्रापि भवति। सपक्षसत्व
विपक्षव्यावृत्तत्वे अनिबद्धे अपि सामर्थ्यादवसेये। अत्र सपक्षः न उल्लिखितः। पर्वते वह्नि अस्ति यथा मानसे इत्यनुमानाकारः उच्यते, तत्र सपक्षः उच्यते महानसः पाकशाला। महानसः अत्र सपक्षभूतः अर्थः अत्र श्लोके नास्ति खलु। पुनः विपक्षः अपि न उच्यते, श्लोके नास्ति। जलाशयः इति स्वीक्रियते खलु, सोऽपि अत्र श्लोके नास्ति। सामर्थ्यादवसे, सामर्थ्यात् नाम तादृशवस्तुनः तादृशवाक्यार्थस्य विन्यासः यः अस्ति तत् सामर्थ्यादेव तद् ज्ञायते, सामर्थ्यादेव ज्ञेये। अवसे नाम ज्ञेये। सपक्ष सत्वं विपक्षव्यावृत्तत्वञ्च अनिबद्धे अपि, अनिबद्धम् अनिबद्धे द्विवचने प्रयोगः। एते द्वे सामर्थ्यात् अवसेये। सामर्थ्यादेव ज्ञेये, सामर्थ्यादेव ज्ञेये नाम वाक्यार्थ विन्यास सामर्थ्यादेव ज्ञेये। व्याकरणशास्त्रे उच्यते खलु, पाणिनिः एवं सूत्रम् उच्चारितवान् इति कारणात् उच्चारसामर्थ्यात् ज्ञायते। तथैव एवम् उक्तमिति कारणात् तत्सर्वं ज्ञेयम्। अन्यत्रापि एवमस्ति इति ज्ञेयम्। तस्मादत्र यत् वाच्यार्थात् लिङ्गरूपात् लिङ्गिनः व्यङ्ग्यार्थस्यावगमः तदनुमाने एव पर्यवस्यति इति तन्न। अनिबद्धे नाम साक्षात् शब्दतः न उक्ते, अनुक्ते इत्येव अर्थः। साक्षात् शब्दतः न उक्ते। वाच्यार्थः लिंगम, बोध्यश्च लिंगी। वाच्यार्थः लिंगम हेतुः यथा धूमः, बोध्यः व्यङ्ग्यार्थः लिंगी साध्यः हेतुमान्। पुनः बोधकः हेतुः यः अस्ति सः पक्षे स्यात्, सपक्षे स्यात्, विपक्षे न स्यात्। पक्षे अस्ति इति तु वाच्यस्तरे उक्तं। कोकपक्षिणोः मध्ये किं जातं? संघटनं विघटनं च अस्ति इति वर्णितवान् शब्दतः। पक्षे अस्ति हेतुः। सपक्षः कः? सपक्षादिकं तत् स्वयं सिच्यते, कल्पनीयमस्माभिः इत्यर्थः। तादृशवाक्यविन्यासादेव कथञ्चित् कल्पनीयं। सामर्थ्यादवसे। श्लोके कविः तथा न वर्णितवान्, आवश्यकता नास्ति तस्य, न वर्णितवान्। शास्त्रकारः वर्णयति, तस्य आवश्यकता अस्ति। शास्त्रप्रमेये एव प्रतिपादनीयः इति कारणात् तत्र स सर्वं विविच्य पृथक् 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 वर्णयति सः, तद्भिन्नं। कवेः सा दृष्टिः नास्ति। वर्णनापरः कविः तादृशं न निबध्नाति सः। श्रोता तत् सर्वं जानीयात् इत्यर्थः। महिमभट्टस्य भावः तत्। तस्मादत्र यत् वाच्यार्थात् लिङ्गरूपात् लिङ्गिनः व्यङ्ग्यार्थस्य आवगमः। वाच्यार्थः अत्र लिङ्गरूपः हेतुरूपः, तादृशवाच्यार्थविन्यासः कृतः। कृष्णः राधिकायाः मुखं यदा पिदधाति तदा कोकपक्षिणोः वियोगः भवति। कृष्णः राधिकायाः मुखं यदा विच्छादयति तदा
कोकपक्षिणोः संयोगः दृष्टः इति वर्णितवान्। तर्हि तत्र वाच्यः अर्थः यः अस्ति सः हेतुभूतः, व्यङ्ग्यः अर्थः साध्यभूतः। अनुमानाकारः कीदृशः स्यात्? राधिकायाः मुखं चन्द्रः कोकपक्षिणोः आत्मदर्शनेन संयोग वियोग कारकत्वात् कर्तृत्वात्। राधिकायाः वदनं चन्द्रः आत्मदर्शनेन कोकपक्षिणोः संयोगकर्तृत्वात् आत्मादर्शनेन कोकपक्षिणोः वियोगकर्तृत्वात्। हेतुर्भवति खलु? अवश्यं भवति। लोके तथा दृष्टमस्माभिः। सपक्षः अस्ति अन्यत्र अन्यत्र। यथा सरित्तीरं तीरे इति वक्तुं शक्यते। जलकेलिस्थानमस्ति अत्र, सरित्तीरम् इति वदामः वयं। सपक्षः। सरित्तीरेऽपि तथा दृष्टमस्माभिः पूर्वं। चन्द्रोदयः सम्भवति चेत्, चन्द्रः अस्ति चेत् संयोगः दृष्टः दम्पत्योः। चन्द्रः यदि न दृश्यते तर्हि वियोगः दृश्यते। इति दृष्टम् अन्यत्र प्रदेशे। तदेविदानीं स्वीकृत्य संयोगः दृष्टः न कोकपक्षिणोः सङ्घटनं विघटनं द्वयमपि करोति। राधिकायाः मुखं न करोति, मुखं यदि चन्द्रः तर्हि करोति। एवं चिन्तनमुत्पद्यते मनसि। सपक्षः अस्माभिः दृष्टः अस्ति पूर्वं, नदीतीरं दृष्टमस्ति। तस्मात् वाच्यार्थः अत्र हेतुः। राधिकायाः मुखं चन्द्रः रूपकालङ्कारः इत्युच्यते। स च व्यङ्ग्यः इत्युक्तं। न व्यङ्ग्यः, सः साध्यः अनुमानेन। राधिकायाः मुखं चन्द्रः कोकयोनोः संयोग वियोगकारकत्वात् कर्तृत्वात्। अनुमाने एव अन्तर्भवति। महिमभट्टैः बहु सम्यक् प्रतिपादितम्। तर्हि दर्पणकारः किं? तन्न दर्पणकारः नाङ्गीकृतः। महिमभट्टस्य पुरस्तादिदानीम् अस्य वाक्यार्थः भवति। चायपानं कृतवान् पूर्वं, किञ्चित् फ्रेश् भवतु दर्पणकारः, तदा उक्तवान् तन्न भवति। भवन्तः ज्येष्ठाः श्रेष्ठाः सन्ति, किन्तु सर्वः सर्वं न जानाति इत्यङ्गीकरणीयं भवता। भवता यत् प्रतिपादितं व्यङ्ग्यार्थः अनुमानप्रमाणेन लभ्यः इति तन्न। व्याप्तिं प्रदर्शयन्तु भवन्तः पूर्वं, तदेव सः गृह्णाति पूर्वं। तथा हि अत्र भ्रमधार्मिक इत्यादौ गृहेष्वनिवृत्त्या विहितं भ्रमणं गोदावरीतीरे सिंहोपलब्धेः अभ्रमणम् अनुमापयति इति तद् वक्तव्यं। तत्र अनेकान्तिको हेतुः। चिन्तनीयमस्ति। व्याप्तिः वक्तव्या। पूर्वम् अन्यत् चिन्तयामः। गतोस्तवर्का इति वाक्यं। सन्ध्यावन्दनं कुरु व्यङ्ग्यार्थः। इदानीं साक्षात् पृच्छामः वयं, गतोस्तमर्कः इत्यत्र अनुमानप्रमाणेन एव सन्ध्यावन्दनं कुरु इति अर्थः लभ्यते इति भवद्भिः यदुच्यते
तत्र प्रष्टव्यमस्ति तत्र व्याप्तिः पूर्वम् उच्यते। व्याप्तिरुच्यते अस्माभिः उच्यताम्। यत्र यत्र सूर्यास्तगमनं तत्र तत्र संध्यावन्दनं कुरु इति अर्थप्रतीतिः। एवं तु नास्ति लोके। यत्र यत्र सूर्यास्तगमनं तत्र तत्र संध्यावन्दनं कुरु, यत्र यत्र चूमः तत्र तत्र वह्निः अस्त्येव। नियतसाहचर्यम् आवश्यकं व्याप्तौ खलु। नियतसाहचर्यं नास्ति चेत् नियतसाहचर्यं विना यः हेतुः उच्यते सः प्रमां न जनयति, तस्मात् प्रमाणं न भवति। प्रमाजनकत्वात् खलु प्रमाणमित्युच्यते। प्रमा यथार्थः। व्यभिचरितः अयं हेतुः, अनैकान्तिको हेतुः। एकान्तिकः स्यात् वस्तुतः हेतुः अनैकान्तिकः अस्ति। ऐकान्तिकः आवश्यकः अस्ति। यत्र यत्र चूमः तत्र तत्र वह्निः। नियतः अयं हेतुः अस्ति। किन्तु गतोस्तमर्कः इत्यत्र संध्यावन्दनं कुरु इति अर्थः साध्यः अस्ति। वाच्यार्थः हेतुः इत्युच्यते तैः। वाच्यार्थकः सूर्यः अस्तं गतवान्, तर्हि व्याप्तिः इत्थमुच्यते यत्र यत्र सूर्यास्तगमनं तत्र तत्र संध्यावन्दनं कुरु इति अर्थप्रतीतिः न दृश्यते। हेत्वाभासः अयं। हेतुवत् आभासते न हेतुः, हेत्वाभासः। महिमभट्टः किम् उक्तवान्? महिमभट्टः किमपि कार्यमस्ति इति गोष्ठीं त्यक्त्वा गतवान्। स्वयं जानाति एतत् न भवति इति। ग्रन्थारम्भे उक्तवान् ध्वनिकारादीनां खण्डनेन वा मम कीर्तिः स्यात् इति ग्रन्थः क्रियते। कीदृशी लज्जा! खण्डनपरकत्वेन एव कीर्तिं प्राप्तुम् इच्छति। स्वयं जानाति फोन् आगतम् इति उक्त्वा गतवान्, मिथ्या एव। गोष्ठीं त्यक्त्वा गतवान् महिमभट्टः। जैमिनिसूत्राणि तस्य शास्त्रे सः स्यात्। दर्पणकारे प्रागेव न हि सर्वं जानाति इति भवतापि स्वीकरणीयम्। पश्यतु कीदृशः अस्ति। एवं भ्रमधार्मिकविस्रब्धः इति श्लोके मा भ्रम इति अर्थः अनुमेयः इत्युक्तवान्। तत्रापि प्रष्टव्यम्। गोदावरीतीरं श्वभीरुभ्रमणायोग्यं दृप्तसिंहवत्वात्। गोदावरीतीरं श्वभीरुभ्रमण अयोग्यं दृप्तसिंहवत्वात्। शशादिवत् इत्युक्तं व्याप्तिः कथ्यतां। व्याप्तिः उच्यते चेत् कीदृशी व्याप्तिर्वक्तव्या? यत्र यत्र सिंहसत्वं तत्र तत्र श्वभीरुभ्रमणायोग्यं। यत्र यत्र सिंहवत्वं तत्र तत्र श्वभीरुभ्रमणायोग्यत्वम्। एवं व्याप्तिः वक्तव्या। एवं नैयत्येन व्याप्तिः न सम्भवति जगति। असम्भवः अयमर्थः। धर्मशास्त्रे अस्ति शुनकस्य स्पर्शः भवति चेत् आचमनं कर्तव्यम्। तस्मात् धार्मिकाः शुनकात् बिभ्यन्ति। एवं कश्चन शूरः कोऽपि स्यात्, व्याधः वा अन्यः शूरः कोऽपि स्यात्, शुनकात् बिभेति। सः वस्तुतः वीरः। शुनकात् जे मास्तु मास्तु भो इति कथयति। यदि सिंहो दृष्टः तर्हि बाणेन एकेनैव बाणेन हन्ति। तादृशसामर्थ्यमस्ति तस्य।
विलक्षणा जनाः सम्भवन्ति। काव्यप्रकाशकारः उक्तवान् गुरोः आज्ञा अस्ति चेत् शिष्यः शुनकात् भीरुः शिष्यः सिंहपर्यन्तं गच्छति। गुरोः आज्ञा अस्ति चेत् अवश्यं गच्छति। गुरोः नाम प्राचीनकालिकः गुरुः प्राचीनकालिकशिष्यः तथा अङ्गीकरणीयः। अन्यथा वयं न गच्छामः इति ब्रूयुः जनाः। गुरोः आज्ञा नाम तथैव। शिशुनाळ शरीफः इति कश्चन आसीत् कर्णाटके। तस्य गुरुः आसीत् गोविन्दभट्टः इति। गोविन्दभट्टः अन्ते तस्य देहत्यागकाले सः ज्ञानी आसीत्। अन्ते शिष्यान् सः आह्वयति। तस्य आह्वानं एषः सम्यक् श्रुत्वा शिशुनाळ शरीफः इति इस्लां जनः शिष्यः, तस्य तादृशी श्रद्धा आसीत्। बहु शीघ्रम् आगतवान्। किं करवाणि गुरो उच्यताम् इति। शयानः अस्ति सः गोविन्दभट्टः। तदा किमुक्तवान्, मम कण्ठे पीडाकारकः कश्चन कफस्य पिण्डः अस्ति। कफस्य पिण्डः तत् केनापि येन केनचिदपि अस्पृश्ये स्थाने स्थापयेत्। कीटः अपि न स्पृशेत्। येन केनचिदपि तत्र स्पर्शः न शक्यः स्यात्। तादृशे स्थाने स्थापयतु। शिशुनाळः झटिति ज्ञातवान् एवमेव अस्ति एतत्। तादृशश्रद्धालुः कफः यः अस्ति कण्ठे तत् बहिः निष्कासितवान् गुरुः। पश्यतु, भवतः मुखं दृष्ट्वा एव एतत् न भवति। एवं निष्कास्य हस्ततः स्वीकुरु शरीफ इति उक्तवान्। शरीफः तस्य ज्ञानमस्ति केवलं हृदयं शुद्धस्थानं मायया न स्पृश्यते। झटिति स्वीकृतवान्। गोविन्दभट्टः उत्थाय ईदृशम् अहं द्रष्टुम् इष्टवान् पूर्वं भवतु तत्त्वमसि। तदा एव तस्य आत्मज्ञानं लब्धम्। इस्लां जनः गुरुशिष्यसम्बन्धो नाम इत्थम्। समर्थ रामदास स्वामिनः अपि श्रीधरस्वामिनं प्रति तथैव कृतवन्तः। अग्निखण्ड नाम अङ्गारः यः भवति स्वीकृत्य पश्यतु हिमखण्डः अस्ति, शिष्यः स्वीकरोतु इति। श्रीधरस्वामी हिमखण्ड एव इति स्वीक्रियते। अग्निखण्ड इति ज्ञायमाने सत्यपि हिमखण्ड इति स्वीक्रियते। अन्यस्मिन् दिने प्रदत्तं कफः दत्तः, सुधा अस्ति बालकः पिबतु इति कृत्वा कफं निष्कास्य ददाति। श्रीधरस्वामी सुधा इति स्वीकरोति। तदा एव तत्त्वमसि इत्युक्तम्। तादृशः शिष्यः सिंहपर्यन्तं मृत्युपर्यन्तं गच्छति। शुनकाद् भीरुः तावत्पर्यन्तं गच्छति अवश्यम्। तस्मात् यत्र यत्र यः शुनकाद् भीरुः सः सिंहाद् बिभेति न भवति।